गीतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः। ॐ शतञ्जीवशरदो वर्धमान इत्यपि निगमो भवति। शतमिति शतं दीर्घमायुः मरुतयेन वर्धयन्ति। शतमेनमेव शतात्मानं भवति। शतमनन्तं भवति। शतमैश्वर्यं भवति। शतमिति शतं दीर्घमायुः। आशास्तेयं यजमानोऽसौ आयुराशास्ते सुप्रजास्त्वमाशास्ते उत्तरां देवयज्ञामाशास्ते भूयो हविष्करणमाशास्ते दिव्यं धामाशास्ते विश्वं प्रियमाशास्ते यदनेन हविषाशास्ते तदस्यात्तदृध्यात् तदस्मै देवारासन्तां तदग्निर्देवो देवेभ्यो वनते वयमग्नेर्मानुषाः इष्टं च वीतं च उभे च नोद्या वा पृथिवी अगुंहसस्पाताम् इह गतिर्वामस्येदं च नमो देवेभ्यः। पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्रमुत्तममहर्भवति। सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। नवो नवो भवति जायमानोऽह्नान् केतुरुषसामेत्यग्रे भागं देवेभ्यो विदधात्यायन् प्रचन्द्रमास्तिरति दीर्घमायुः। ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्त्वानातपग्गुस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। ॐ सुमङ्गलीर्यं वधूरिमागं समेतपश्यता स उभाग्यवस्ये दत्त्वा याधास्तं विपरेतना। ॐ क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागं शतभिषग्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सत्।